अय्यप्प अष्टोत्तर शतनामावली। ॐ महाशास्ताय नमः। ॐ महादेवाय नमः। ॐ अनादेवस्तुताय नमः। ॐ अव्यक्ताय नमः। ॐ लोककर्त्रे नमः। ॐ लोकवर्थे नमः। ॐ लोकहर्ते नमः। ॐ परात्पराय नमः। ॐ त्रिलोकरक्षाय नमः। ॐ धम्बिने नमः। ॐ तपस्विने नमः। ॐ भूतसैनिकाय नमः। ॐ मन्त्रवेदिने नमः। ॐ महावेदिने नमः। ॐ मारुताय नमः। ॐ जगदीश्वराय नमः। ॐ लोकाध्यक्षे नमः। ॐ अग्रगण्ये नमः। ॐ श्रीमते नमः। ॐ अप्रमेयपराक्रमाय नमः। ॐ सिंहारूढाय नमः। ॐ गजारूढाय नमः। ॐ हयारूढाय नमः। ॐ महेश्वराय नमः। ॐ नानावस्त्रधराय नमः। ॐ अनघाय नमः। ॐ सनाविद्याविशारदाय नमः। ॐ सनारूपधराय नमः। ॐ वीराय नमः। ॐ सनाप्राणिसेविताय नमः। ॐ भूतेशाय नमः। ॐ भूतिदाय नमः। ॐ भृत्याय नमः। ॐ भुजङ्गभूषणोत्तमाय नमः। ॐ इक्षुध्वंमिने नमः। ॐ पुष्पबाणाय नमः। ॐ महारूपाय नमः। ॐ महाप्रभुवे नमः। ॐ महादेविसुताय नमः। ॐ मान्याय नमः। ॐ महान्विताय नमः। ॐ महागुणाय नमः। ॐ महाकृपाय नमः। ॐ महारुद्राय नमः। ॐ वैष्णवाय नमः। ॐ विष्णुपूजकाय नमः। ॐ विघ्नेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ भैरवाय नमः। ॐ षण्मुखध्रुवाय नमः। ॐ मेरुशृङ्गसमासनाय नमः। ॐ मुनिसङ्घसेविताय नमः। ॐ देवाय नमः। ॐ भद्राय नमः। ॐ गणनाथाय नमः। ॐ गणेश्वराय नमः। ॐ महायोगिने नमः। ॐ महामायणे नमः। ॐ महाज्ञानिने नमः। ॐ महास्थिराय नमः। ॐ देवशास्त्रे नमः। ॐ भूतशास्त्रे नमः। ॐ भीमसाहसपराक्रमाय नमः। ॐ नागराजाय नमः। ॐ नागेशाय नमः। ॐ व्योमकेशाय नमः। ॐ सनातनाय नमः। ॐ सगुणाय नमः। ॐ निर्गुणाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराश्रयाय नमः। ॐ लोकाश्रयाय नमः। ॐ गणाधीशाय नमः। ॐ चतुष्षष्टिकलात्मिकाय नमः। ॐ समयजुर्वधर्वणरूपाय नमः। ॐ मल्लकासुरभञ्जनाय नमः। ॐ त्रिमूर्तिने नमः। ॐ दैत्यदमने नमः। ॐ प्रकृतये नमः। ॐ पुरुषोत्तमाय नमः। ॐ ज्ञानिने नमः। ॐ महाज्ञानिने नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ कल्पवृक्षाय नमः। ॐ महावृक्षाय नमः। ॐ विभूतिदाय नमः। ॐ संसारतापविच्छेत्रे नमः। ॐ पशुलोकभयङ्कराय नमः। ॐ लोकहन्त्रे नमः। ॐ प्राणहदात्रे नमः। ॐ परगर्वभञ्जनाय नमः। ॐ सर्वशास्त्रतत्त्वज्ञानाय नमः। ॐ नीतिमतये नमः। ॐ पापभञ्जनाय नमः। ॐ पुष्कलापूर्णसंयुक्ताय नमः। ॐ परमात्मने नमः। ॐ सताङ्गतये नमः। ॐ अनन्तादित्याकाशाय नमः। ॐ सुब्रह्मण्यानुजाय नमः। ॐ बलिने नमः। ॐ भक्तानुकम्पने नमः। ॐ देवेशाय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ पूर्णापुष्कलसमेत हरिहरपुत्र अय्यप्पस्वामिने नमः।